कन्वर्टिङ्ग् अपि आवश्यकम्। किमपि संशयः अस्ति वा? स्पष्टं वा? वयम् उदाहरणं पश्यामः। उदाहरणं दृष्ट्वा किमपि संशयः अस्ति चेत् पृच्छन्तु। अत्र प्रथमः नियमः किं? प्रातिपदिकान्ते यः नकारः, प्रातिपदिकस्य अन्ते नकारः भवति चेत् तत्र माषवापिन् इति अस्ति। माष इत्युक्ते किं? माषः पुल्लिङ्गशब्दः। माषः इत्युक्ते पल्स्। वापिन् इत्युक्ते यः वपति। अत्र माषान् यः वपति सः माषवापिन्। माषः इत्युक्ते पल्स्. So somebody is sowing the pulse. So the person who sows the pulse, he is Mashavapin iti artha. Meduvada, Masha Pupam, they said. So yaha Mashan Vapati, saha Mashavapin. Tatra Mashavapin, the Nakaraha. Kim Bagini? Masha इत्युक्ते किमपि पल्स्। माषभूपम् इति वदामः किल। सो माषः इत्युक्ते पल्स्। आम्, उरद्दाल्। वापि यः वपति इत्युक्ते सोयिङ्ग्। यः माषान् वपति सः माषवापिन्। अतः पुल्लिङ्गे प्रातिपदिकं किं भवति? माषवापिन् इति भवति। प्रातिपदिकस्य अन्ते नकारः अस्ति। कृषकः कृषकः अपि वक्तुं शक्नोति, किन्तु अत्र माषवापिन् इत्युक्ते कृषकः एव इति न अर्थः किल। कोऽपि वपनं कर्तुं शक्नोति। अतः अत्र माषवापिन् रूपं कथं भवति? माषवापि, माषवापिनौ, ये सर्वे गुणिन् शब्दवत्। यथा गुणिन् शब्दवत् पुल्लिङ्ग नकारान्तशब्दः किल, तस्य रूपाणि कथं भवति? तादृशमेव माषवापिन् अपि। अत्र कुत्र कुत्र नकारः अस्ति तत्र सर्वत्र विकल्पेन नत्वं भवति। अतः रूपद्वयं, क्षम्यताम्, अत्र द्वितीया विभक्ति द्विवचने बहुवचने अस्ति, तदनन्तरम् एकवचने सर्वेषु रूपेषु भवति, तदनन्तरं षष्ठी सप्तमी द्विवचने, षष्ठी बहुवचने, तत्र सर्वत्र नकारः अस्ति इति कारणेन नत्वं विकल्पेन भवति। स्त्रीलिङ्गे अपि प्रातिपदिकं माषवापिन् इति भवति। तदनन्तरं स्त्री प्रत्यय योजयित्वा माषवापिनी इति भवति। माषवापिनी नदीशब्दवत्, तस्य रूपाणि नदीशब्दवत् भवति। माषान् वपते या सा। महोदय, अत्र प्रश्नः। स्त्री अत्र माषवापि इति पुल्लिङ्गपदे माषवापि गुणिन् शब्दवत्। गुणिन् शब्द किं भवति? नकारान्त शब्दः किल। गुणिन्, गुणी, गुणिनौ, गुणिनः इत्येव भवति किल। मम प्रश्नः, पूर्वस्मिन् स्लैड् मध्ये भवती एतद् तु केवलं किं नपुंसकलिङ्गे एव, नपुंसकलिङ्गस्य द्वितीया बहुवचने एव भवति इति उक्तवती किल, प्रथमा द्वितीया बहुवचने। आम्, किन्तु अत्र प्रातिपदिकान्त नकारः इति अस्ति किल। तत्र किम् अस्ति? अत्र द्विवचने उदाहरणं दत्तं किल। तत्र माषवापिन्
न प्रातिपदिकस्य अन्ते नकारः अस्ति पुल्लिङ्गपदम् अस्तु अतः प्रथमसूत्रात् द्वयोरपि समीचीनमस्ति अस्तु प्रथमसूत्रेण एव तत्र नत्वं भवति एतेषु पदेषु क्षम्यताम् एतेषु पदेषु किं भवति नत्वस्य आदेशः विकल्पेन भवति नत्वं तत्र प्रातिपदिकस्य अन्ते नकारः अस्ति अतः तत्र माशवापिन् तत्र नत्वं विकल्पेन भवति रूपाणि ते सर्वाणि रूपाणि स्त्रीलिङ्गे अपि माशवापिन् इति प्रातिपदिकं भवति किन्तु तत्र स्त्री प्रत्यय योजयित्वा यथा नदी तादृश माशवापिनी इति स्त्रीलिङ्गे भवति तस्य रूपाणि नदी शब्दवत् भवति अस्ति वा स्पष्टं वा किमपि संशयः अस्ति वा संशयः अस्ति एव परन्तु अधिकम् उदाहरणं पश्यामश्चेत् तस्य निवारणं भवति इति आम् अतः तत्र प्रातिपदिकं पुल्लिङ्गे अपि माशवापिन् इति अस्ति स्त्रीलिङ्गे अपि माशवापिन् इति अस्ति किन्तु तत्र स्त्रीप्रत्यये योजयित्वा माशवापिनी इति भवति अतः तत्र माशवापिनी इत्येव प्रातिपदिकं भवति पूर्वं प्रातिपदिकं माशवापिन् तदनन्तरं स्त्रीप्रत्यये योजयित्वा तत्र माशवापिनी इति भवति माशवापिनी नदी शब्दवत् अस्ति अतः रूपाणि नदी शब्दवत् भवति अहं न दर्शितवती किन्तु जानान्तु स्त्रीलिङ्गे विरलः एव अस्ति अतः अहं न तस्य रूपाणि न दर्शितवती नुमीयः नकारः तत्र नपुंसकलिङ्गे कुत्र भवति प्रथमा विभक्ति बहुवचने द्वितीया विभक्ति बहुवचने भवति रूपाणि एतादृशम् अस्ति फलशब्दवत् अत्र माशवाप इत्येव प्रातिपदिकं नकारस्य आगमः प्रत्यये भवति तत्र प्रातिपदिके किमपि न भवति नकारं कुत्र अस्ति इत्युक्ते नकारः प्रत्यये एव अस्ति अतः प्रत्यये माशवापानि योजयित्वा आनि इति योजयित्वा माशवापानि इति प्रथमा विभक्ति बहुवचने भवति द्वितीया विभक्ति बहुवचने अपि भवति एकनिमिषम् अतः तत्र पश्यतु माशवाप एव अहं स्वीकृतवती किमर्थं चेत् तत्र पुल्लिङ्गे स्त्रीलिङ्गे अपि अस्ति नपुंसकलिङ्गे अपि तत्पदम् अस्ति इति कारणेन अहं तदेव स्वीकृतवती किन्तु प्रातिपदिकं भिन्नः भवति पुल्लिङ्गे माशवापिन् स्त्रीलिङ्गे माशवापिनी नपुंसकलिङ्गे माशवाप फलशब्दवत् अस्ति अतः यथा फलं फले फलानि इति भवति तादृशं तत्रापि भवति महोदय प्रश्नः किमर्थं फलशब्दस्य तत्र केवलं फलानि एव आगच्छति परन्तु तत्र तत् समस्तपदं नास्ति अस्तु फलानि निमित्तवर्ण एव नास्ति किल अहम् उदाहरणार्थम् अस्तु पुष्पाणि स्वीकुर्वन्तु नो चेत् पत्राणि स्वीकुर्वन्तु पुष्पाणि उत्तमं सत्यं तत्र एकमेव पदमस्ति अतः भिन्नसूत्रेण भवति रसाभ्यां नोनः अट्कुप् वाङ्गं व्यवायति किन्तु तत्र किम् अस्ति पदद्वयमस्ति किल माशा इति अस्ति तदनन्तरं वाप इति अस्ति अतः समस्तपदम् इत्यनेन भिन्नसूत्रेण भवति नत्वम् आम् आम् वयम् उदाहरणानि पश्यामः तदनन्तरं स्पष्टं भवति इति चिन्तयामि विभक्तौ नकारः इत्युक्ते तत्र तृतीया विभक्ति एकवचने भवति षष्ठी विभक्ति बहुवचने भवति पुल्लिङ्गे नपुंसकलिङ्गे तत्रापि विकल्पेन नत्वं भवति वयं किमर्थं प्रातिपदिकं प्रत्ययविषये वयं पठितवन्तः नियमे समासः इत्युक्ते
केषु पदेषु भवति समासः? सुबन्तस्य एव समसः सुबन्तेषु भवति। सुबन्तं कथं वयं प्राप्नुमः? सुबन्तं पदं कथं भवति? सुबन्तस्य केवलं प्रातिपदिकं स्वीकृत्य तस्य योजनं भवति समस्तपदे। प्रातिपदिकं योगः सुप्रत्यय। सुबन्तम् इत्युक्ते किं? प्रातिपदिकं योगः सुप्रत्यय। अतः एव प्रथमः नियमः प्रातिपदिकस्य विषये अस्ति, द्वितीयनियमः तृतीयनियमः सुप्रत्ययस्य विषये अस्ति। अवगच्छति वा? किमर्थं तत्र प्रातिपदिकस्य विषये अस्ति, किमर्थं तत्र प्रत्ययस्य विषये अस्ति इति? सुबन्तम् इत्युक्ते प्रातिपदिकं योगः सुप्रत्यय। तत् प्रातिपदिके किं भवति इति विषये प्रथमः नियमः अस्ति। सुप्रत्यये नकारः कुत्र भवति, कथं नत्वं भवति इति विषये द्वितीयनियमः तृतीयनियमः अस्ति। किन्तु द्वितीयनियमः केवलं नपुंसकलिङ्गविषये एव। केवलं नपुंसकलिङ्गे प्रथमाविभक्ति बहुवचने द्वितीयाविभक्ति बहुवचने नकारस्य आगमः तत्र अस्ति इति कारणेन केवलं नपुंसकलिङ्गे नकारस्य आगमः भवति। अतः नुम् सम्बद्ध नकारः इत्युक्ते केवलं प्रथमा विभक्ति द्वितीया विभक्ति बहुवचने भवति नपुंसकलिङ्गे। विभक्ति सम्बन्धी नकारः अन्येषु विभक्तिषु, अन्येषु इत्युक्ते तृतीया विभक्ति एकवचने षष्ठी विभक्ति बहुवचने, तत्र किमर्थं भवति इति विषये विभक्ति सम्बन्धी नकारः अस्ति। किन्तु अत्र अहं केवलं तृतीया विभक्ति एव स्वीकृत्य अहम् उदाहरणं दर्शितवती। ता इति सुप्रत्ययः, तृतीया विभक्ति एकवचनस्य सुप्रत्ययः टा। टा स्थाने तत्र एतस्य सूत्रेण इन इति आदेशः भवति। तां सिंह सामिनात्स्याः इति सूत्रेण टा स्थाने इन इति आदेशः भवति। तत्र इन प्रत्यये इन नकारः अस्ति, अतः तत्रापि नत्वं भवति। अतः प्रथमः नियमः प्रातिपदिकस्य विषये, द्वितीयनियमः तृतीयनियमः प्रत्ययस्य विषये अस्ति। द्वितीयनियमः प्रत्ययः इत्युक्ते केवलं नपुंसकलिङ्गस्य प्रत्ययः। तृतीयनियमः तृतीया विभक्ति एकवचने षष्ठी विभक्ति बहुवचने पुल्लिङ्गे अपि नपुंसकलिङ्गे अपि। वयम् उदाहरणं पश्यामः, तदनन्तरं किमपि संशयः अस्ति चेत् पृच्छन्तु। तत्र कुमति च इति अपि सूत्रमस्ति, तदनन्तरं वयम् अभ्यासं कुर्मः। कुमति च इति सूत्रं किं वदति? क वर्गवति उत्तरपदे। तत्र एतस्मिन् सूत्रं प्रातिपदिकान्त नुम् विभक्तिषु सूत्रस्य अनन्तरं भवति। अतः एतेन सूत्रेण नित्यं नत्वं भवति, विकल्पेन न। पूर्वसूत्रे प्रातिपदिकान्त नुम् विभक्तिषु सूत्रे नत्वं विकल्पेन भवति, किन्तु कुमति च इति सूत्रेण नत्वं नित्यं भवति। पश्यामः उदाहरणं। दौर्योगः भाग्येन। तत्र दौर् इति पूर्वपदं, तत्र निमित्तवर्णः अस्ति वा? अस्ति, रेपः अस्ति। भाग्येन इति उत्तरपदं, तत्र मध्ये अपि सर्वे वर्णाः अव्यवधायकवर्णाः, अतः नत्वं भवति एव। किन्तु सूत्रे कु इति अस्ति। कु इत्युक्ते कावर्गः, कावर्गीय सर्वे वर्णाः। तत्र उत्तरपदे कावर्गीय वर्णः अस्ति चेत् नत्वं नित्यं भवति, न तु विकल्पेन। अतः यदा वयं दौर्भाग्येन केन सूत्रेण भवति इत्युक्ते कुमति इति सूत्रेण, कुमति च इति सूत्रेण नत्वं नित्यं भवति इति वक्तुं शक्नुमः।
किन्तु पूर्णतया वक्तव्यं। कथं वक्तव्यं? दौर्भाग्येन इति तृतीया विभक्ति एकवचनम्, अतः प्रातिपदिकान्त नुं विभक्तिषु इति सूत्रेण नत्वं विकल्पेन भवति, किन्तु कुमति च इति सूत्रेण अत्र भार्गेन इति अस्ति किल, तत्र गकारः अस्ति किल, कावर्गीयवर्णः, अतः कुमति च इति सूत्रेण नत्वं नित्यं भवति, न तु विकल्पेन। कंटिन्यूएशन। अत्र प्रातिपदिकान्त नुं विभक्तिषु इति सूत्रम् आदौ भवति। तस्मिन् सूत्रे तेन सूत्रेण वयं किं चिन्तितवन्तः? ओ, तत्र नकारः अस्ति, अतः प्रातिपदिकान्त नुं विभक्तिषु इति सूत्रेण तत्र तृतीया विभक्ति एकवचनम् अस्ति इति कारणेन नत्वं विकल्पेन भवति इति। किन्तु उत्तरपदे गकारः अस्ति, कावर्गीयवर्णः अस्ति, अतः नत्वं नित्यं भवति। अनेन सूत्रेण नत्वं नित्यं भवति, अतः न तु वैकल्पिकः, तत्र नत्वं नित्यं भवति। एतत् सूत्रं नास्ति, आं महोदय, एतत् सूत्रं नास्ति चेत् तत् पूर्वसूत्रं यथा भवती पाठितवती तस्मात् सूत्रात् अनुसारं दौर्भाग्येन अपि इति भवितुम् अर्हति किल। दौर्भाग्येन इति न केवलं नत्वस्य आदेशं विना दौर्भाग्येन इति अपि वक्तुं शक्यते, परन्तु एतत् सूत्रं निश्चयेन मैंडेटरी करोति, अतः आम् आम् सत्यं सत्यम्। अतः उत्तरपदे कावर्गीयवर्णः अस्ति चेत् कुमति च इति सूत्रेण नत्वं नित्यमेव भवति। अत्र वर्षभोग्येन तत्रापि तादृशम्। ओ, भोग्येन इति अस्ति, तृतीया विभक्ति एकवचनम्, अतः प्रातिपदिकान्तनुं विभक्तिषु इति सूत्रेण तत्र विकल्पेन भवति इति वयं चिन्तयामः। किन्तु उत्तरपदे गकारः अस्ति, गकारः उत्तरपदे अस्ति चेत् कावर्गीय किमपि वर्णः तत्र अस्ति चेत् तत्र नत्वं विकल्पेन न भवति, नित्यम् एव भवति। चक्रवाकेन अपि तादृशमेव। वयं किञ्चित् अभ्यासं कुर्मः, तदनन्तरं स्पष्टं भवति। अत्र कार्यवाहिनी इति अस्ति, ईकारान्त पदं, यथा नदी तादृशं कार्यवाहिनी इति अस्ति। अतः पुल्लिङ्गपदं वा स्त्रीलिङ्गपदं वा नपुंसकलिङ्गपदं वा तत्र अस्ति, किम् अस्ति तत्र? स्त्रीलिङ्गपदं, स्त्रीलिङ्गपदं, सत्यम्। अतः स्त्रीलिङ्गपदम् इत्यनेन तत्र कार्यवाहिनी इति प्रथमा विभक्ति एकवचनरूपं स्त्रीलिङ्गे, कार्यवाहिनी इति प्रातिपदिकं तस्य। यथा मया पूर्वम् उक्तं, कार्यवाहिनी इति प्रातिपदिकं, किन्तु तत्र ई योजयित्वा, स्त्रीप्रत्यये ई योजयित्वा कार्यवाहिनी इति भवति, नदीशब्दवत् तस्य रूपम्। अतः प्रथमा विभक्ति एकवचने अस्ति, कार्यवाहिनी इति रूपम्। तत्र प्रातिपदिकान्त नकारः, किमर्थं? प्रातिपदिकस्य अन्ते एव नकारः अस्ति, अतः प्रातिपदिकान्त नकारः। तत्र त्रयः विषयाः सन्ति खलु एतस्मिन् सूत्रे, अतः अस्माभिः वक्तव्यं केन नियमेन भवति इति। प्रातिपदिकान्त नकारः वा, नुं सम्बन्धि नकारः वा, विभक्तिषु नकारः वा इति वक्तव्यं। प्रातिपदिकान्त नकारः इत्यनेन तत्र नत्वं विकल्पेन भवति। तत्र कार्यवाहिनी कार्यवाहिनी रूपद्वयमपि साधुरूपम्, एकं रूपं नत्वरहितरूपम्, एकं रूपं नत्वसहितरूपम्, अतः रूपद्वयं भवति। रविमयूकेन कोऽपि वक्तुं शक्नोति वा? तत्र रवि इति
रवि अहं प्रयत्नं करोमि वा? करोतु महोदय। रवि इति पूर्वपदं मयु हम्म, मयु मयूखेण मयूकः इति वा मयूखिन् वा मयूकः मयूकः इत्युक्ते मयूकः किरणः। इति इत्युक्ते किरणः। किरण किरणः सत्यम् आ, अतः तत्र रेपस्य पूर्वपदे रेपस्य आदेश निमित्तः अस्ति इति कारणात् उत्तरपदे मयूखेण इति आगच्छति तत्रापि व्यवधायक अक्षराणि न सन्ति मध्ये अतः रविमयूखेण इति आगच्छति अनन्तरं अत्र उत्तरपदे कवर्गः अस्ति अतः कुमति च इति सूत्रेण अपि निश्चयेन केवलं तत्र णत्वस्य आदेशः भवति एव। आम् सत्यम्। अतः किं वक्तव्यम् इत्युक्ते विभक्तिसम्बन्धी नकारः किल तत्र तृतीया विभक्ति भवति अतः विभक्तिसम्बन्धी नकारः। येषु क्षम्यताम् अनेन सूत्रेण नत्वं विकल्पेन भवति। प्रातिपदिकान्तनुं विभक्तिषु च इति सूत्रेण नत्वं विकल्पेन भवति परन्तु उत्तरपदे कावर्गीयवर्णः अस्ति अतः कुमति च इति सूत्रेण नत्वं नित्यं भवति न तु विकल्पेन। एतादृशं वयम् उक्त्वा पठन्ति चेत् वयं सूत्रमपि कण्ठस्थीकर्तुं शक्नुमः। अतः पुनः पुनः तादृशम् उक्त्वा एव वयं स्मर्तुं शक्नुमः। एतादृशं वदन्ति चेत् सम्यक् भवति किन्तु गृहपाठे एतादृशं न लेखनीयं केवलं कुमति च इति सूत्रेण नत्वं नित्यं भवति तत् पर्याप्तं। किन्तु वयं यदा अभ्यासं कुर्मः तस्मिन् समये एतादृशं पूर्णतया उक्त्वा वयं कुर्मः चेत् सम्यक् भवति। अतः रविमयूखेन इति वयं अत्र का वर्गः का वर्णः अस्ति का वर्गीयवर्णः अतः उत्तरपदे अस्ति इति कारणेन कुमति च इति सूत्रेण नत्वं नित्यं भवति किन्तु सम्पूर्णतया तत्र मयूखेन तृतीया विभक्ति एकवचनम् अतः विभक्तिसम्बन्धी नकारः प्रातिपदिकान्तनुं विभक्तिषु च इति सूत्रेण नत्वं विकल्पेन भवति इति वयं चिन्तितवन्तः किन्तु उत्तरपदे कावर्गीयवर्णः अस्ति इति कारणेन कुमति च इति सूत्रेण नत्वं नित्यं भवति न तु विकल्पेन इति वक्तव्यम्। अस्तु किन्तु गृहपाठे केवलं कुमति च नित्यं नत्वं भवति तत्पर्याप्तम्। अतः एकमेव रूपं भवति रविमयूखेन। वर्षभोग्येन तत्रापि अत्र किम् अस्ति पूर्वपदे वर्षः पूर्वपदे तत् रेपः निमित्तवर्णः अस्ति नत्वस्य कार्यम् उत्तरपदे भवति। अत्र मध्ये अव्यवधायकवर्णाः एव सन्ति किन्तु उत्तरपदे गकारः अस्ति भोग्येन इति विभक्तिसम्बन्धी नकारः किन्तु प्रातिपदिकान्तनुं विभक्तिषु च इति सूत्रेण नत्वं विकल्पेन भवति परन्तु उत्तरपदे गकारः अस्ति इति कारणेन नत्वं नित्यं भवति अतः एकमेव रूपं भवति वर्षभोग्येन एव। अतः गृहपाठे एतादृशं लिखन्तु। हर्षभावेन कोऽपि प्रयत्नं करोति वा? तत्र पूर्वपदं किम् उत्तरपदं किम्? पूर्वपदं रेफा अस्ति सर्वं
उत्तरपदे उत्तरपदे नकारः अस्ति अत्र। नकारः अस्ति। किन्तु किन्तु कुमति न भवति। आम्, कुमति च न भवति, तत्र कवर्गीयवर्णः नास्ति। परन्तु हर्षभावेन त्रयः विषयः सन्ति किल, त्रयः नियमाः। प्रातिपदिकान्त नकारः तेन नियमेन भवति वा, नो चेत् विभक्तिसम्बन्धी नकारः प्रातिपदिक अस्ति तस्मात् भवति। तत्र विभक्तिरूपमेव अस्ति खलु, तृतीया विभक्ति एकवचनं। तृतीया विभक्ति एकवचनं कस्य नियमे भवति, कस्मिन् नियमे भवति? प्रातिपदिकान्त नकारः वा, विभक्तिसम्बन्धी नकारः वा, नो चेत् नुम् सम्बन्धी नकारः वा, केन नियमेन भवति? न जानामि भवान्। तत्र नकारस्य आदेशः विकल्पेन, नत्वस्य आदेशः विकल्पेन एव भवति किल? आम्, विकल्पेन भवति। विभक्तिसम्बन्धी नकारः एव तत्र। विभक्तिसम्बन्धी नकारः। तत्र कुमति इति सूत्रस्य प्रयोगः न भवति अत्र। न भवति, अतः न वक्तव्यं। केवलं कावर्गीयवर्णः अस्ति चेत् कुमति च तस्य प्रसक्तिः अस्ति। तत्र कावर्गीयवर्णः नास्ति इति कारणेन कुमति च न आवश्यकम्। विकल्पेन एव तत्र भवति। रामचन्द्रमहोदय, अत्र विभक्तिरूपं किम् इति पश्यतु। तत्र रामेण तादृशं भोग्येन इति अस्ति, अतः तृतीया विभक्ति एकवचनं किल। अतः विभक्तिसम्बन्धी नकारः एव अत्र आगच्छति खलु। अत्र स्मरन्तु, यदा प्रातिपदिकान्त नकारः वयं कथं ज्ञातुं शक्नुवन्ति इत्युक्ते, तत्र नपुंसकलिङ्ग प्रथमा विभक्ति बहुवचने नास्ति, द्वितीया विभक्ति बहुवचने नास्ति चेत्, तृतीया विभक्ति एकवचने पुल्लिङ्गे नपुंसकलिङ्गे नास्ति चेत्, षष्ठी बहुवचने पुल्लिङ्गे नपुंसकलिङ्गे नास्ति चेत् प्रातिपदिकान्त नकारेण एव भवति इति अर्थः। अतः वयं ज्ञातुं शक्नुमः, अत्र विभक्तिरूपं न इति अस्ति चेत् अन्ते तत्र तृतीया विभक्ति एकवचनमेव भवति। यथा रामेण, तादृशं मयूकेन, तादृशं भोग्येन, भावेन। नाम इति अस्ति चेत् षष्ठी विभक्ति बहुवचनं, तदपि विभक्तिसम्बन्धी नकारेण एव भवति। अस्तु वा? अतः हर्षभावेन तत्र रूपद्वयं भवति, तत्र विकल्पेन भवति। हर्षभावेन, हर्षभावेन इति रूपद्वयम्। क्षोभावहानि, क्षोभावहानि इति, क्षोभा इति पूर्वपदम्, उत्तरपदं वहानि इति अस्ति। तत्र किं भवति, केन नियमेन भवति? तत्र अहं प्रयत्नं करोमि वा महोदय, भवान् करोति वा महोदय? केनापि क्रियते चेत् अहं तूष्णीं भवामि, नो चेत् अहं करोमि। पूर्वपदे शकारः भवति महोदय। सम्यक्, पूर्वपदे शकारः अस्ति, निमित्तवर्णः। उत्तरपदे मध्ये सर्वे वर्गाः। किमर्थम्? ऐ डोण्ट् रिमेम्बर्। अस्तु, चिन्ता मास्तु भगिनि। कोऽपि प्रयत्नं करोति वा? तत्र षकारस्य निमित्तः अस्ति, अतः उत्तरपदे नकारः भवितुम् अर्हति। परन्तु तद् पदान्ते
आम्, तत् नुम् इति निम् इति उपसूत्रात् अनुसृत्य विकल्पेन क्षोभावाहिनी अपि क्षोभावहानि अपि क्षोभावहानि इत्यपि भवितुम् अर्हन्ति। तत्र कुमुति च इति सूत्रस्य प्रयोगः नास्ति। सम्यक् सम्यक्। तत्र क्षोभावहानि यथा फलानि यथा पुष्पाणि तादृशं वहानि। अतः ह्रस्व इकारः अन्ते भवति चेत् नपुंसकलिङ्ग प्रथमा विभक्ति बहुवचने नो चेत् द्वितीया विभक्ति बहुवचने अस्ति इति अस्माभिः अवगन्तव्यम्। दीर्घ अस्ति चेत् स्त्रीलिङ्गपदं, किन्तु तत्र वहानि इति अस्ति, यथा फलानि पुष्पाणि वस्त्राणि तादृशं वहानि इति अस्ति। अतः नपुंसकलिङ्गस्य रूपमेव प्रथमा विभक्ति बहुवचने अपि तादृशमेव भवति, द्वितीया विभक्ति बहुवचने अपि तादृशम् अपि भवति। नुम् सम्बन्धि नकारः। किमर्थम्? अत्र नकारस्य आगमः नपुंसकलिङ्गे कुत्र भवति? प्रथमा विभक्ति एकवचने द्वितीया विभक्ति प्रथमा विभक्ति बहुवचने द्वितीया विभक्ति बहुवचने प्रत्यये भवति। आनि इति प्रत्यये भवति। अतः तत्र नुम् सम्बन्धि नकारः इति नियमेन प्रातिपदिकान्त नुम् विभक्तिषु च इति सूत्रेण विकल्पेन भवति, वैकल्पिकः। अतः रूपद्वयं भवति अत्र, क्षोभावहानि नो चेत् शोभावहानि इति। क्षोभा पूर्वपदं, तत्र शकारः अस्ति, निमित्तवर्णः। वहानि इति उत्तरपदं, तत्र नकारः अस्ति, मध्ये अव्यवधायकवर्णाः सन्ति, अतः नत्वं भवति, किन्तु विकल्पेन नत्वं भवति अनेन सूत्रेण। अस्तु, प्रयोगेण तत्र प्र उपसर्गः, योगेन अथवा प्र पूर्वपदं, योगेन उत्तरपदं। कोऽपि वक्तुं प्रयत्नं कुर्वन्ति वा? कोऽपि वक्तुं शक्नोति वा? उपसर्गे ऋकारः अस्ति, योगेन तत्पदे नकारः भवति। इट्स् तृतीया विभक्ति सम्बन्ध नकारः। मध्ये खवर्गः अपि अस्ति। अहं सूत्राणि न जानामि। कुमति च इति सूत्रं। कावर्गः अस्ति किल, कावर्गीयवर्णः गकारः अस्ति, अतः कुमति च इति सूत्रं। सूत्रेण नत्वं नित्यं भवति वा विकल्पेन भवति वा? नित्यं। सत्यं, नित्यं भवति। नित्यं भवति, विकल्पेन न भवति, नित्यं भवति। तत्र विभक्ति सम्बन्धी नकारः। किमर्थं? तत्र तृतीया विभक्ति एकवचने अस्ति अन्ते, अतः विभक्ति सम्बन्धी नकारः भवति। कुमति च इति सूत्रमपि तत्र भवति। किमर्थम्? अत्र कावर्गीयवर्णः अस्ति, गकारः अस्ति। गकारः अस्ति चेत् उत्तरपदे, कावर्गीय किमपि वर्णः उत्तरपदे अस्ति चेत् कुमति च इति सूत्रेण नत्वं नित्यं भवति। अतः एकमेव रूपं प्रयोगेण। अहं पुनः मीटिंग् एंड करोमि, तदा पुनः सर्वे आगच्छन्तु कृपया, क्षम्यताम्। अद्य एतादृशमेव गतिः, अतः अहं रेकार्डिंग स्टॉप करोमि। सर्वे कृपया पुनः आगच्छन्तु, मीटिंग एंड करोमि।
Sukumaradya come back again because of the problem in the. Yeah. अद्य किमपि some problem is अतः क्षम्यताम्